श्रीराम रमणं शमनं भवतापभयाकुलपारिजनम् अवधेश सुरेश रमेश विभो शरणागत मागत पाहि प्रभो। नमो नमः। आदरणीय निर्णायक महोदय प्राचार्य आगंतुक राज्य स्तरीय संस्कृत छात्र प्रतियोगितायां सर्वेषां स्वागतम्। वयं चमोली जनपदस्य देवाल विकास खण्डस्य हिमालयन पब्लिक स्कूलस्य छात्र छात्रा भवतं समक्षं लघुनाटकं प्रस्तुतं गच्छामः। धन्या एषां भारतस्य भूमि यस्मिन् अनेके देवी देवताः जाताः। एतेषु मर्यादा पुरुषोत्तम भगवान श्री रामः सर्वेषां ज्ञातास्ति। भगवान श्री राम 14 वर्षं कष्ट प्रवासं सम्पन्नः अयोध्या प्रत्यागतवान्। तदा तस्य राज्याभिषेकं जातं, परन्तु दैवकारणात् सीता माता प्रवासं महर्षि वाल्मीकि आश्रमे निवासं। तदा तस्य वीरो पुत्रो लवकुश जन्यामास। अस्माकम् इदं लघुनाटकं सुकुमार्यो विषये अस्ति। अयोध्या नगरे भगवान श्री रामः अश्वमेध यज्ञ क्रियते, यस्मिन् कारणात् तस्य कीर्तिः संपूर्णो जगति भविष्यति। यस्मिन् मातु सीताया मूर्तया स्वोपविष्ट यज्ञ कृतिज्ञा। अग्रे कथा भवद्भ्यः स्वरेभ्यः प्रस्तुतं कुर्मः। नमो स्वाहा। लक्ष्मण आम भ्राताश्री अश्वमान्यतु यो आज्ञापयति महाराज। यज्ञस्य महाअश्वः चतुर्दृशो रघुकुलस्य कीर्ति प्रसार्य से विजयं प्राप्नोषि। शत्रुघ्न त्वमनेन अश्वशः गच्छ, यत्र गन्तुम् इच्छति तत्र गच्छतु। यदि कस्यचित् तस्य शिरः आवाहनं पठित्वा तत् निवार्यते तर्हि भवतः अद्यं युद्धं कृत्वा मुक्तं भविष्यति। इयं पूजा भवतः पुनरागमनपर्यन्तं नित्यं भविष्यति। रघुकुलस्य कीर्तिध्वजे अधुना भवतः हस्ते अस्ति। भवतो आदेश अनुसारे महोदया भटो अश्व प्राप्नुता। हेलो भ्राता कुश केवलं पश्यतु तत् किम्। हेलो भ्राता अश्वयी दृश्यते। आम्, किं सुन्दर अश्व। समीपो गत्वा पश्यामः। आम्, आगच्छतु। सुन्दरं, यत् सुन्दरम् अलङ्कृतः। किमर्थमयं छत्रः अस्माकं
भविष्यते। किन्तु राज्ञो एतादृशे लघुकाष्ठे उपविष्टुं शक्नोति वा? राज्ञपुत्री स्यात्। तस्य किमपि लिखितमासीत्। राजराजेश्वर अयम् अश्वमेधस्य अश्व ब्रह्मनाथ त्यक्तः अस्ति। यस्य पुरतः प्रमाण करोति स महाराज रामस्य तस्य युद्धं भविष्यति। अस्तु एतत् युद्धस्य आह्वानम् अस्ति तर्हि वयं स्वीकुर्मः। आश्रमे वदनाम। हे बालको, त्वं तो कुत्र नेसि? न एषः महाराज रामस्य स्वः। दृष्टः अतः अहम् आहारं स्वीकृतवान्। यदि इच्छसि तर्हि युद्ध कृत्वा स्वगृहाण। हे अधुना दुष्ट बालको, भवन्तः पाठ पाठयन्ति। प्रतीक्षा बालकः, प्रतीक्षा। भ्राता पश्यन्तु वयं तान् कथं पराजितवन्तः। आम्, आनन्दम् आसीत् भ्राता। अश्व पश्यामः। अस्माकं सैनिकानाम् एता स्थितिः कीर्तिवानम्। आम्, वयं स बालकः अस्मत्। यकस्मिन् त्वा गृहीत्य मिन्दितौ सहसम्। प्रथम भ्रुवि बहन महाराज राम आसीत् वा? तर्हि त्वा अत्र आगतः अस्माभिः महाराज रामेण सह युद्धं कुर्वन्तु। अतः अयम् अश्व अपि इतः नागमिष्यति। वयं स्वीकुर्मः, त्वा गत्वा प्रेषसि। न महाराज रामेण सह अश्वं दास्यामः। भवतः सुझावस्य उपयोगं कुर्मः। भवतो अग्रेजस्य उपदेशेन सह अश्वस्य ललाटे एकं लिखितम् आसीत्। पश्यामः ता गुरुभन्ति किम् उपदिष्टवान्। भ्राता शत्रुघ्नजी सह युद्धं कियत् आनन्दमासीत्। अधुना पश्यामः कोन नेतुम् आगच्छति। अश्वं गृहीतवानम् अस्माकं पुरतः उपस्थितः। श्रीमन् अश्वं वयं गृहीतवन्तः। किम् उक्तवान्? किं त्वम् एवम् अस्माकं सैनिकायाम् एतादृशी शत्रुघ्न अचेतनं कृतम्? आमन्ये को भवितुम् अर्हति? भवतः एतत् साहसम्। कृपया स्वस्य परिचयं ददातु। को भवतः अस्ति? अहं लक्ष्मणं राजा रामस्य अनुजः। लक्ष्मणं, किं त्वं रामो नासि? भवतः भ्रातरः अस्मान् भयभीताः सन्ति वा? शान्तः, अश्वशान्तता त्यजतु। युद्धान्तरम् एतत् अन्तरम् एव दास्यामः। युवं मूर्खः बालकः शीघ्र अश्वप्रतः गच्छतु। युद्ध कृत्वा अश्वगृहाण। आम्, यदि भवतः रोचते सम्यकम् अस्ति। सावधानम्। त्वमपि सावधान भव।
पुष्पाणि प्राप्तुं गच्छामि त्वा अश्वं रक्षणं करोषि। आं भ्राता, यदि रामः आगच्छति तर्हि अहं निवारयिष्यामः। सुंदर बालकः किं तौमेव यज्ञस् अस्मृतवान् आम्। परन्तु वयं श्रीध्वन्त आसन् यत् भवन्तो दवो बालिकास्तः वयं शवसि श्रुतो दो भात्रस्तः। मम भक्तितः प्रतीयते एता तेजस्वी बालकः माता सीताया भगवान श्री रामस्य च पुत्रस्तः। सुंदर किं सुंदर त कस्य पुत्र शस्त्राणि त्वा परिचयं युद्धभूमि। सुंदर किं सुंदर त कस्य पुत्र युद्धान्तरमेतद् भवनदस्ति। त्वं मावदं त्वं रामः वा? न अहं तस्य दासो भरत सवी प्रणाम महाराज। आयुष्मान भव। परन्तु वयं स भवतः सह युद्धं कृत्वा बाध्यन्ते। परन्तु सयुद्धं कर्तुं न इच्छामः, केवलम् अस्माकम् अश्वः ग्रहीतुम् इच्छामः। अश्वं केवलं महाराज रामाय एव दास्यामः। अतः वयमपि अश्वेन सह अस्माभिः सह आगच्छतु। बन्धीभूत्वा न, मां स्वामी कृत्वा। हनुमजी त्वा चतुरः असि, परन्तु वयं त्वा जाले न पतिष्यामः। अनेका प्रश्नोत्तरी अधुना यूयं गतः महाराज रामः प्रेषयन्तु। वही विषमं त्वं एतासानि प्राणि शीघ्रमेव छिन्दत्यानि। भ्राता अहं भोजनमान्याम्। हे भ्राता, हनुमत जी इस समय अपि दन्तवान् स्ताय। पान् स्वीकुर्म त्वा गत्वा प्रेष्यसि। स्वामी शिशुस्को रोटिका एव भृत्यस् पर्याप्तम्। शत्रुघ्न, हेलो लक्ष्मण, भरत, हेलो। अस्माकं सेनाय एषा स्थिति एतद् आश्चर्य यत् विश्वासे न कर्तुं शक्यते। हनुमत्, त्वम् अत्र कुञ्चित् उपविष्टः। भगवान् अस्मिन् समये कोऽपि भवतः समाया न कर्तुं शक्नोति। अहं तेषां बन्दी अस्मि। भवन्तो दृष्ट्वा विश्वासे न भवति यत् भवन्तो एतत् सर्वं कृतवन्तो। वयं प्रमाणस्य अस्माभिः महाराज रामेण सह प्रमाणं करोषि। आं भगवान्, एतत् परं सत्यम्, एत एवम् अकरोत्। इदानीं भवतः श्रद्धा अस्ति, इदानीं किं वदसि? अयम् अश्वः अस्माकं राज्यस्य शोभा। किमर्थं त्वं गृहात्? स्वस्य परिचयं ददातु, को भवतः अस्ति? अहं राम इक्ष्वाकु वंशजः। प्रणाम महाराज।
आयुष्मान भव अश्वं केवलं प्रथम शीर्षे पठित्वा गृहाण आवाहनं स भवतः क सम्बन्ध यतः तस्य अहङ्कारः अस्ति त्वा जगति श्रेष्ठ नायक मनुष्य वयं च क्षत्रिय स्मः एतत् आह्वानं च स्वीकुर्मः बालकः त्वं कस्य पुत्रोऽसि युद्धान्तरमेतद् भवनदस्ति अहं च स युद्धं कृत्वा न इच्छामि अतः गातुं इच्छामः अश्वमेधं नो देहि वयं च भवदवीय भवन्तः न दण्डिष्यामः वयं जित्वा अश्वं गृहाण अस्मात् बलात् मा कुरु त्वा धनुत्प्रयुध्यसि बालः अपराधानं दण्डं दद्मः प्रतीक्षाराम किं करोषि एतत् बालवचनेषु प्रविशय किं विपत्ति करोषि प्रणाम गुरुदेव आयुष्मान भव त्रिषु नारीषु वृद्धेषु बालकेषु च रक्षणं राज्यं दायित्वम् अस्ति महर्षि अयं बालकः अतीव हठः अस्ति बालाः एवं हठिनः भवन्ति लवकुश त्वं किमर्थ शस्त्राणि गृहीतवान् किमर्थ त्वया अश्वं पुरतः गृहीताम् गुरुदेव दवे कारणे प्रथम शीर्षे भ्राता कुश महाराज रामीन् प्रति केचन प्रशंसा पठित्वा सन्ति भवान् के प्रश्नानां पृच्छति महाराज त्वं मर्यादा पुरुषोत्तम पुण्यभाय किमर्थं व्यक्तवान् एषः साधारणस्य मानवधर्मस्य राजधर्मस्य च भेदः अहं स्वस्य राजकर्तव्यं यथावत् आचरितवान् लवकुश अयोध्यावासिभ्यः स्वप्रश्नानाम् उत्तराणि प्रच्छेद्यानि अधुना महाराजं समायाच्य प्रत्यागच्छतु महाराज क्षमस्व अस्माभिः किमपि दण्डं दातुम् इच्छति तर्हि वयं स्वीकुर्मः वयं किमपि दण्डं न दातुमिच्छामः अधुना चैतन्यास्त्रेण सर्वेषाम् अचेतनतां भग्यन्तु हनुमते प्रणाम गुरुदेव आयुष्मान भव यज्ञस्व स्वं गृह्णासि आम गुरुदेव आगे से प्रणाम माताश्री आयुष्मान भव माता माता वयं रघुकुलस्य सम्पूर्णसैन्येन पराजितवन्तः किम् उक्तवान् किं तव राम लक्ष्मण भरत सेनेन सह युद्धं कृतवान् आम् मा परस्परं युद्धं कृत्वा अवरुद्धवान् युद्धान्तरमेतद् भवनदस्ति किं महाराज राम तत्र आगतः आम् मा परन्तु गुरुदेव तस्य युद्धम् अवरुद्धवान् हे राम माता हे पुत्रो किं दुष्टा त्वं कृत्वां श्रीरामः भवतु पिता अस्ति तव च तव युद्धायाम् आह्वानं दातव्यम् मातः क्षमासौ स्वयम् अयोध्या गत्वा पितुः क्षमा याचिष्यामः अश्वेन सह पुनः अयोध्या प्रत्यागतवान् लवकुश माता सीता ज्ञातवान् भगवान् श्रीरामः तस्य पिता अस्ति अत्र ज्ञात्वा स अयोध्या आगतः
पुत्र लवकुश भवतो चरणो नमस्ते कुर्मः। उपो भवतः पुत्रा इति वदतः अस्य किं प्रमाणम्? हे राम, प्रणाम महर्षि। आयुष्मान भव। उभो भवतः पुत्रो सतः, सीता च सर्वथा शुद्धा पवित्रा च। गुरुदेव, सीता स्वयस्य पतिव्रतायां शपथं कृतं शक्नोति वा? महाराज राम, सीता शुद्धि सप्तम कुर्यात्। अस्मात् पूर्वा सर्वे सदस्या आचार्या मातरः सर्वे देवी देवता शरणावन्तु। अहं वाल्मीकि अस्मि, मम मुख्यात् कदापि असत्यं न निगृह्णात्। एतत् प्रमाणेन वदामि। अहं सीता सा श्री रघुनाथ जी विहाय अन्यस्य पुरुषस्य विषये न चिन्तयामि। यदि एतत् सत्य अद्य पृथिवी माता मम अंके स्थानात् दातव्याम्। श्री राम विहाय अन्य पुरुष न जानामि। यदि एतत् सत्य अद्य पृथिवी माता मम अंके स्थानात् दातव्याम्। श्री राम मया मात्रा सर्वदा पूजयामि। यदि एतत् सत्य अद्य पृथिवी माता मम अंके स्थानात् दातव्याम्। श्री राम एव सर्वदा पूजयामि। यदि एतत् सत्य अद्य पृथिवी माता मम अंके स्थानात् दातव्याम्। उत्थिष्ठ राम, पुत्रां च दन्तिकां गृहीतां, पितुः धर्मः च अनुसत्य। हे पुत्र लवकुश, प्रणाम पिताश्री। आयुष्मान भव। भगवान श्री रामः अपि इदानीं तस्य पुत्रो इति ज्ञातवान्। अन्ते अस्मात् पृथिव्यां माता जन्मे सीता माता अस्ति। अस्मात् पृथिव्यां विलीनो अस्ति। भगवान श्री रामः लवकुश दत्तवान् पश्चात् भारतस्य भूमि राजा अभवत्। एतेन वयम् अस्माकं लघुनाटकं समापनं कुर्मः। नीलां भुजक्षां मलिकोमलाङ्गं सीता समारोपितु वामभागं पाणामहसा यज्ञचारुचापं नमामि रामं रघुवंशनाथं। सर्वे वदन्ति भगवान श्री रामचंद्रस्य जी जय। सूरज एतत् लक्ष्मणस्य रूपेण दीक्षा, एतत् भरतस्य रूपेण महेश, एतस्य शत्रुघ्न रूपेण दीपिका, एतस्य वाल्मीकि रूपेण आरुषि, एतस्य सीता रूपेण प्राची, एतत् लव रूपेण रिया, एतत् कुश रूपेण दिव्यांशी, एतत् भट्ट रूपेण गौरव, अहम वादक आदर्श, एतत् वादक अमन। चलो हो गया।